and freedom won. Inqilab Zindabad. Azad Hind Zindabad. Your window to rising India. India's voice on global platforms. Latest news from India and around the world. In-depth analysis of global headlines. Watch DD India in your country. Available for downlink in Middle East countries. STTV broadcast is available through the satellite GSAT 17 at 93.5 degrees east. HDTV broadcast is available through the satellite GSAT 10 at 83 degrees east. For technical details, scan here. Switch to DD India now. Your window to rising India. India's voice on global platforms. Latest news from India and around the world. In-depth analysis of global headlines. Watch DD India in your country. Available for downlink in Central Asian countries. STTV broadcast is available through the satellite GSAT 17 at 93.5 degrees east. HDTV broadcast is available through the satellite GSAT 10 at 83 degrees east. For technical details, scan here. Switch to DD India now. नरेन्द्र मोदी अद्य भारत बांग्लादेशयोः मध्ये मैत्री सेतोः उद्घाटनं करिष्यति। प्रधानमंत्री कार्यक्रमावसरे त्रिपुरायां नैक मूल रूपाधायी परियोजना उद्घाटनमथ च शिलान्यासमपि विधास्यति। प्रधानमंत्री नरेन्द्र मोदी अद्य नवदिल्ल्यां श्रीमद्भगवद्गीतायाः पाण्डुलिपिनां भाष्याणां च एकादश खण्डान् लोकापर्शयति। अवसरे अस्मिन् जम्मू कश्मीरस्य उपराज्यपालः मनोज सिन्हा, प्रख्यात विद्वान् डॉक्टर करण सिंहः उपस्थितौ भविष्यतः। भारते अधुना पर्यन्तं 26,000+ जनेभ्यः कोरोना सूच्यौषधं दीयत। षष्टि वयो वर्षाधिकेभ्यः 74,285,144,00 जनेभ्यः। राज्यसभायां आयव्यय पत्रस्य संसत्रस्य द्वितीये नैके दिनानि विधेयकानि सूचीबद्धानि सन्ति। महिला सशक्तिकरणस्य विषये महिला सांसदेभ्यः अवसरदानाय आग्रहः कृतः। ब्रिटेन देशेन उक्तं यत् भारतस्य कृषि परिष्कार विधि भारतस्य निज विषयः अस्ति। ब्रिटेन देशेन इतोपि भणितं यत् लोकतांत्रिक देशे विधि व्यवस्था प्रवर्तनस्य अधिकारः अस्ति। अभिवादये अहमस्मि अनिता, अत्र भवतां भवतीनाञ्च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य भारत बांग्लादेशयोः मध्ये मैत्री सेतोः उद्घाटनं करिष्यति। दृश्य श्रव्य तंत्र माध्यमेन कार्यक्रमे सम्मिलितः भविष्यति। भारतस्य त्रिपुरा बांग्लादेशयोः मध्ये प्रवाहमाना फेनी नद्याः उपरि सेतुः निर्माणं भूत्वा सज्जितः अस्ति। एषा एव नदी द्वयोः देशयोः सीमायाः विभाजनं करोति। प्रायः 1.9 किलोमीटर मितं उन्नतं सेतोः निर्माणे 33,000+ व्ययः अभवत्। प्रधानमंत्री कार्यक्रमावसरे त्रिपुरायां नैक मूल रूपाधायी परियोजना उद्घाटनमथ च शिलान्यासमपि विधास्यति। प्रधानमंत्री नरेन्द्र मोदी सबरू नगरे एकीकृत निरीक्षण स्थान स्थापनाय आधार शिलान्यासमपि करिष्यति।
प्रधानमंत्री नरेन्द्र मोदी अद्य नवदिल्ल्यां श्रीमद्भगवद्गीतायाः पाण्डुलिपिनां भाष्याणां च एकादश खण्डान् लोकार्पयिष्यति। एते खण्डाः एकविंशति विद्वद्भिः सम्पादिताः वर्तन्ते। श्रीमद्भगवद्गीतायां भारतीय विद्वद्भिः व्यापकं तुलनात्मकं च भाष्यं प्रस्तुतम्। अवसरेऽस्मिन् जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हाः प्रख्यात विद्वान् डॉक्टर करण सिंहः उपस्थितौ भविष्यतः। श्रीमद्भगवद्गीता संस्कृतस्य दुर्लभ मूलभाष्य हस्तलिखित रूपेण अस्ति। प्रायः श्रीमद्भगवद्गीतां एकल व्याख्याभिः सह प्रस्तुतीकरणस्य प्रचलनम् अस्ति। धर्मार्थ समिति द्वारा प्रकाशिता पाण्डुलिपिः असाधारण विविधता भारतीय लेखनस्य सूक्ष्मता च साकं पूर्णं कृतमस्ति। येषु शंकर भाष्य समेत्य भाषानुवादः अपि सम्मिलितः अस्ति। डॉक्टर कर्ण सिंह धर्मार्थ समितेः संचालकः वर्तते। द्वाविंशत्युत्तर द्विसहस्रतमे वर्षे स्वतंत्र भारताय एक महत्वपूर्ण वर्षः भविष्यति। यदा वर्षः अमान्ये स्वतंत्रतायाः पञ्चसप्ततिः वर्षः। अस्मै अवसराय नामपि प्रदत्तं स्वतंत्रतायाः अमृत महोत्सवः। स्वतंत्रतायाः पञ्चसप्ततिः वर्षाणां समारोहम् अमानयितुं संघटित राष्ट्रिय समितिं सम्बोधयता नरेन्द्र मोदिना पञ्चस्तम्भानाम् उल्लेखः कृतः। विशेषरूपेणापि निगदितं यत् स्वाधीनतायाः इतिहासेन समं आगामी पञ्चविंशति वर्षाणां नीतिरपि प्रस्तुता भवेयुः। नरेन्द्र मोदिना उदीरितं यत् भारतस्य प्रत्येक मनसः पर्वः भवेत् आह्वानं कृतम्। अवसरः एतादृशः भवेत् यस्मिन् स्वाधीनता संग्रामस्य भावना प्रदर्शिता भवेत्। देशस्य वीरभटेभ्यः श्रद्धांजलिः, तेषां स्वप्नानां भारतदेशः भवेत् इति अस्माकं संकल्पः भवेत्। स्वसंबोधने गतपञ्चसप्ततिः वर्षाणां देशस्य उपलब्धयः विश्वस्य समक्षं प्रस्तुताः यत् आगामि पञ्चसप्ततिः वर्षेषु किं किं करणीयम्। आजादी का अमृत महोत्सव, आजादी के 75 साल के इस आयोजन के लिए हम सब ने जो विचार आए थे उसको जब समेटते थे तो एक मोटा मोटा जो खाका बनता था वो पांच स्तंभ में हम उसको विभाजित कर सकते हैं। एक तो फ्रीडम स्ट्रगल, आइडियाज एट 75, अचीवमेंट्स एट 75, एक्शंस एट 75 और रिजॉल्व एट 75। हमें इन पांचों को लेकर आगे बढ़ना है। प्रधानमन्त्रिणा नरेन्द्र मोदिना स्वतन्त्रतायाः अमृत महोत्सवः इति समितेः उपवेशनं सम्बोधितम्। प्रधानमन्त्रिणा कथितं यत् स्वतन्त्रतायाः पञ्चसप्ततिः वर्षस्य पर्व एवं भवेत् यस्मिन् स्वाधीनता संग्रामस्य भावनायाः तस्य त्यागस्य च अनुभूतिः भवेत्। सेनानियों के इतिहास में उतनी जगह नहीं मिली, उतनी पहचान नहीं मिली, उनकी जीवन गाथा भी हमें जन जन तक पहुंचानी है। हमारे देश का शायद ही कोई ऐसा स्थान हो, कोई ऐसा कोना हो जहां से किसी न किसी भारत माँ के बेटे बेटी ने अपना योगदान न दिया हो, बलिदान न दिया हो। उन सब के बलिदान, उन सब के योगदान की, उन महान प्रेरक कहानियां भी जब देश के सामने आएगी तो वो अपने आप में बहुत बड़ी प्रेरणा का स्रोत होने वाला है। भारते अधुना पर्यन्तं 26,200,000 जनेभ्यः कोरोना सूच्यौषधम् अदीयत। केन्द्रीय स्वास्थ्य मन्त्रालयीय सूचनानुसारं सोमवासरीय रात्रिकालीन 9 वादनपर्यन्तस्य अनुसारं 98,585,000-26,2,00,000 सूच्यौषध प्रयोगः 84,551,000-47,00,000 जनेषु स्वास्थ्यकर्मिभ्यो सम्पन्नः। तत्रैव द्विक्रमे प्रथमपङ्क्तिस्थ कर्मकरेभ्यः 81,73,87,00,000 जनेभ्यः औषधप्रयोगे व्याधीयत। एतदनन्तरं षष्टिवयोवर्षाधिकेभ्यः 74,285,000-41,00,000 जनेभ्यः अथ च 18,00,000-95,000-55,000-60,00,000
पञ्चचत्वारिंशदधिकैकदशवर्षीयेभ्यः लाभार्थिभ्यः अथ च गभीर रोगग्रस्तेभ्यः कोरोना सूच्यौषधम् अदीयत। राज्यसभायाम् आयव्ययपत्रस्य संसत्सत्रस्य द्वितीये दिने नैकानि विधेयकानि सूचीबद्धानि सन्ति, येषु राज्यसभायाम् आर्बिट्रेशन एंड काउंसिलिएशन अमेंडमेंट बिल, नेशनल इंस्टीट्यूट ऑफ फूड टेक्नोलॉजी इंटरप्रेन्योरशिप मैनेजमेंट विधेयकानि सूचीबद्धानि सन्ति। राज्यसभायाम् अद्य जलशक्ति मंत्रालयस्य कार्यक्रमस्य चर्चापि भविष्यति। संसत्सत्रस्य द्वयोः सदनयोः कार्यवाही प्रातः 11 वादने भविष्यति। संसदः आयव्यय सत्रस्य द्वितीय चरणस्य प्रथम दिवसे ह्यः लोकसभायाः कार्यान्वयनस्य प्रारम्भात् प्राक् सदनस्य द्वाभ्यां सांसदाभ्यां सप्तपूर्व सांसदेभ्यः च निधने श्रद्धांजलिः प्रदत्ता। सदनस्य कार्यान्वयनम् एकहोरायाः कृते स्थगितः। पञ्चवादने यदा लोकसभायाः कार्यान्वयनं प्रारम्भं जातं तदा कांग्रेस सहित विपक्षदलानां सांसदसदस्यैः पेट्रोल मूल्यानाम् उपरि सदने विवादः प्रारम्भः कृतः। लोकसभाध्यक्षेण सदनस्य कार्यान्वयं सुचारुरूपेण संचालनाय प्रार्थना कृता। सममेव महिला सशक्तिकरणस्य विषये महिला सांसदेभ्यः अवसरदानाय आग्रहः कृतः। विवादकारणात् सदनस्य कार्यान्वयं 7 वादने यावत् स्थगितासीत्, तदनन्तरं एकदिवसस्य कृते स्थगिता। महिला दिवसस्य अवसरे लोकसभाध्यक्ष ओम बिरलाया सदनस्य कार्यान्वयन समये महिला सांसद सदस्यान् वचनस्य संसद संचालनस्य च कार्यं महिलापीठासीनेन करणस्य निर्णयः कृतः। वुमन एम्पावरमेंट के बारे में अभी चर्चा है, इसीलिए और सभी वुमन अभी महिला को आपने समर्पित किया है। सारे दुनिया में आज महिला दिवस मना रहे हैं, इसीलिए हम इस सदन में भी महिला को इज्जत देंगे और महिला सशक्तिकरण के बारे में चर्चा करेंगे। पूरा चर्चा होने दो, रात तक चर्चा चलने दो, हमको कोई इतराज नहीं है। इसीलिए आपने जो निर्णय किया वो सराहना करते हुए मैं आपको अभिनंदन करते हुए मैं सभी महिलाओं को भी मैं निवेदन करता हूं, कृपया आप चर्चा में सभी पार्टी का चर्चा में भाग ले, जो कुछ भी विषय रखना है कृपया रखो और हम चर्चा के लिए तैयार है। कोलकातायां स्ट्रैंड मार्गे सद्य एव पूर्वी रेलवे इत्यस्य नवकोलाघाट भवनस्य 13 तले ह्यः सायं भीषण अग्निदाह कांडे 9 जनाः मृताः। अवसरे अस्मिन् केन्द्रीय रेल मंत्री पीयूष गोयलो अवादीत यत् अस्मिन् दुर्भाग्य पूर्णा अग्निदाह दुर्घटना कांडे संजाते। रेलवे द्वारा राज्य सर्वकाराय यथासंभवं सहायता प्रदत्ता वर्तते। आतंकवादस्य इदं स्वरूपं देशे अनेकवारं दुग्गोचरं अभवत्। देहली अपि दुराचारेण प्रभावित अस्ति। 2008-2010 वर्षे देहल्यां अनेकवारं बम विस्फोटं जातं, यस्मिन् 26 जनाः प्राणान् अत्यजन्। अस्य विस्फोटस्य कारणं द्वौ आतंकिनौ आस्ताम्। द्वौ अपि आतंकिनौ बटला हाउस संघर्षे मारितौ। एकेन तु आत्मसमर्पणं कृतम् आसीत्, परं द्वाभ्याम् आतंकिभ्यां पलायनं कृतम्। येषु एकः निगडितः अपि च पञ्चमः आरिज खानः बटला हाउस विवादे साकेत न्यायालये दोषी उद्घोषितः। दण्डस्य घोषणा मार्च मासस्य 15 दिनांके भविष्यति। नेशनल टेस्टिंग एजेंसी इति संस्थया संयुक्त प्रवेश परीक्षा मुख्यस्य फरवरी मासस्य 21-20 शततम्याः परीक्षायाः परिणामः समुद्घोषितः, यस्यां 6 अर्थिभ्यः 100 NTA लक्ष्यमानांको अपि समधिगतः। मार्च मासस्य 15 दिनांकात् 18 दिनांकपर्यन्तं JEE मेन इति परीक्षायाः द्वितीय सत्र समारोज्यते। अप्रैल मई मासयोः चास्याः तृतीय चतुर्थ सत्रे अपि प्रवर्तितारौ। ब्रिटेन देशेन उक्तं यत् भारतस्य कृषि परिष्कारः विधि भारतस्य निज विषयः अस्ति। ब्रिटेन देशेन इतोपि भणितं यत् लोकतांत्रिक देशे विधि व्यवस्था प्रवर्तनस्य अधिकारः अस्ति, एतस्योपरि विदेशी संसदि चर्चा नैव भविष्यति। ब्रिटेन प्रशासनेन उक्तं यत् अभिव्यक्तेः स्वतन्त्रतायाः अधिकारः सर्वेभ्यः देशेभ्यः महत्वपूर्णम् अस्ति। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।
Thank you.